కుమారాకల్పసేవ్యాయ వజ్రిదృగ్విషయాయ చ సువర్చలాసుతన్యస్త సైనాపత్యభరాయ చ. దేవసేనాధిపతి కుమారస్వామి ఈ వెంకటాచల క్షేత్రంలో త్రికాలములయందు స్వామిని అర్చించి స్వామి అనుగ్రహంతో తారకాసురుణ్ణి సంహరించడానికి తగిన శక్తిని పొందాడు. అలాగే ముల్లోకాలకు అధిపతి అయిన దేవేంద్రుడు స్వామి సాక్షాత్కారాన్ని పొందాడు. అంతేకాక సువర్చనాసుతుడికి సీతాన్వేషణకై సేనాధిపతి బాధ్యతను అప్పచెప్పాడు. ఆ శ్రీరాముడే ఈ శ్రీ వెంకటేశుడు. అటువంటి వేదవేద్యుని దివ్య సన్నిధానంలో ప్రపంచ శాంతికై శ్రీ వెంకటేశ్వర భక్తి ప్రసార మాధ్యమంలో ప్రత్యక్ష ప్రసారం ద్వారా ఋగ్వేద పారాయణం చేస్తూ ఉన్నాం. భారతస్య ప్రతిష్ఠే ద్వే సంస్కృతం సంస్కృతిస్తథా. భారతదేశపు విశిష్టతలు రెండు, సంస్కృతం సంస్కృతి. భా అంటే జ్ఞానం. జ్ఞానరతులైనటువంటి ఋషుల తపోభూమిగా ఈ భారతదేశము ప్రసిద్ధిని పొందింది. ఏతద్దేశ ప్రసూతస్య సకాశాత్ అగ్రజన్మనః స్వం స్వం చరిత్రం శిక్షేరన్ పృథివ్యాం సర్వమానవాః. ఇటువంటి ఈ పవిత్ర భూమి యందు అవతరించినటువంటి అగ్రజన్ములైన మహాత్ములు, పుతాత్ములైన ప్రణవోపాసకులైన మహర్షులు, సిద్ధులు, సంతులు ఉండేవారు. వారి వద్దకు ప్రపంచ నలుమూలల నుండి వచ్చి పరిప్రశ్న సేవాదులను చేసి వారి ద్వారా తత్వజ్ఞానాన్ని పొంది ఆ జ్ఞానాన్ని వారి వారి దేశాలలో ఆచరించి కృతార్థులయ్యారు. అందువలనే భారతదేశము విశ్వగురువు. ఇటువంటి సమస్తమైన తత్వవాంగ్మయానికి సంస్కృత సంస్కృతులకు మూలస్రోతస్సు వేదములు. ఆ వేదములలో అగ్రవేదమైన ఈ ఋగ్వేదాన్ని శ్రీ వెంకటేశ్వరుని యొక్క అనుగ్రహంతో మానవాళులకు సకల శ్రేయస్సు కలగాలని ఈనాటి వేదపారాయణాన్ని ప్రారంభిద్దాం. ఓం అశ్వావతీతి శలర్చస్య సూక్తస్య రాహుగణో గౌతమ ఇంద్రో జగతి అశ్వావతి ప్రథమో గోషు గచ్చతి సుప్రావీరింద్రమర్త్యస్తవోతిభిః తమిత్ప్రణక్షివసూనా భవీయసా సింధుమాపో యథాభితో విచేతసః ఆపో న దేవీరుపాయంతి హోత్రియామవః పశ్యంతి వితాతం యథా రజాః ప్రాచైర్దేవాసః ప్రణాయంతి దేవయుం బ్రహ్మ ప్రియం జోషయంతే వరా ఇవ అధిద్వయోరథా ఉక్త్యా అంబచో యతస్రోచా మిథునాయాసా పర్యతాః అసంయత్తో వ్రతేతే క్షేతి పుష్యాతి భద్రా శక్తిర్యజామానాయ సున్వతే ఆదంగీరా ప్రథమందాధిరేవయా ఇద్ధాగ్నాయ శమ్యాయేసు కృత్యయా సర్వం పణే సమావిందంత భోజనమశ్వావంతం గోవంతమాపశున్నరాః యజ్ఞైరథర్వా ప్రథమః పథస్తాతే తతః సూర్యో వ్రతపాదేన ఆజాని ఆగాజదుషనా కావ్యస్స చ యమస్యా జాతమమృతం యజామహే బర్హిర్వాయత్స్వాపత్యాయ విద్యతేర్కో వా శ్లోకమాఘోషాతే దివి గ్రావాయత్ర వదాతి కారురుక్ష్యా అస్తస్యేదింద్రో అభివిత్వేషూరణ్యతి అసావీతి వింశత్యుజస్య సూక్తస్య
आहूगणो गौतम इन्द्रः आद्याशलनुष्टुभः सप्तम्याद्यास्तिस्र उष्णिहः दशम्याद्यास्तिस्रः पन्तयः त्रयोदशाद्यास्तिस्रो गायत्र्यः षोडश्याद्यास्तिस्रस्त्रिष्टुभः अन्त्ये द्वे बृहती सतो बृहत्यौ असा विसोमा इन्द्रदेशविष्ठधृष्णवागाहि आत्वा वृणत्विन्द्रियं रजः सूर्यो न रश्मिभिः इन्द्रमिद्धरी वहतो प्रातिधृष्टशवसम् ऋषीणां च स्तुतिरुपायज्ञं च मानुषाणाम् आदिष्ठवृत्रहन् रथैः युक्ता ते ब्रह्मणा हरि अर्वाचीनं सुते मनोग्रावा कृणोतु भग्नुना इममिन्द्रसुतं पिबज्येष्ठममर्त्यं मदम् शुक्रस्य त्वाभ्यक्षरन्धाराऋतस्य सादाने इन्द्राय नूनमर्चतोक्तानि च ब्रवीतना सुतामत्सुरिन्दावो ज्येष्ठन्नमस्यतासः न किष्वद्रथीतारो हरि यदिन्द्र यच्छासे न किष्ट्वानो मज्मना न किस्वश्वानशे य एक इद्विदया ते वसुमत्तायदाशुषे ईशानो अप्रातिष्कुत इन्द्रो अङ्गा कदामर्तामराधसम्पदाक्षुम्पामिव स्फुरत् कदा नः शुश्रवद्गिर इन्द्रो अङ्गा यश्चिद्धित्वा बहुभ्य आसुतावाम् आविभासति उग्रं तत्पद्यते शव इन्द्रो अङ्गा स्वादोरित्थाविषूवतो मध्वः पिबन्ति गौर्याः या इन्द्रेण सयावारीर्वृष्णा मदन्ति शोभसे वस्वीरनस्वराज्यम् ता अस्य पृशनायुवः सोमम् श्रीणन्ति पृश्नायः प्रिया इन्द्रस्य धेनवो वज्रम् हिन्वन्ति सायाकं वस्वीरनस्वराज्यम् ता अस्य नमासा सहस्र पर्यन्ति प्रचेतसः व्रतान्यस्य सश्चिरे पुरूणि पूर्वचित्तये वस्वीरनस्वराज्यम् इन्द्रो दधीचो अस्तभिर्वृत्राण्यप्रातिष्कुतः जघानानवतीर्नवा इच्छन्नश्वस्य यच्छिरः पर्वतेष्वपश्रितम् तद्वीरच्छर्यणावादी अत्राह घोरामन्वतनामत्वष्टुरपीक्ष्यम् इत्था चन्द्रमासो गृहे को अद्य युङ्क्ते धुरिगारुतस्य शिमीवतो भामिनो दुर्हृणायून् आसन्नीषून् हृत्स्वसोमयो भून्य एषां भृत्या वृणधः सजीवात् क ईशते दुज्यते को विभाय कोमं सते सन्तमिन्द्रं को अन्ति कस्तोकाय क इभायोतरायेधि प्रवत्तन्वे एको जनाय को अग्निमीट्टे हविषा घृतेन सृजाय जाता ऋतुभिर्ध्रुवेभिः
कस्मै देवा आवाहनाशु होमकोमं सते वीतिहोत्रस्सु देवः त्वमङ्गप्रशंसिषो देवश्चाविष्ठमर्त्यम् न त्वदन्यो माघवन्नस्ति मर्डितेन्द्रब्रवीमि वचाः माते राधांसि माता ऊतयो वसोऽस्मान् कदाचनादभन् विश्वाचन उपमिमीहिमानुषवसूनि चर्षणिभ्यः प्रये शुम्भन्त इति द्वादशर्चस्य सूक्तस्य राहुगणो गौतमो मरुतो जगति पञ्चम्यन्त्ये त्रिष्टुभौ प्रये शुम्भन् ए जनायो न सप्तायो यामन् रुद्रस्यासूनवः सुदंसासः रोदासीः मरुतश्चक्रिरे वृधे मदन्ति वीरा विदथेषु घृष्वायः त उक्षितासो महिमानामाशत दिवि रुद्रासो अधिचक्रिरे सदाः अर्चन्तो अर्कम् जनयन्त इन्द्रियमधिश्रियो दधिरे पृश्नीमातरः गोमातरो यच्छुभयन्ते अञ्जिभिस्तनूषु शुभ्रादाधिरे विरुक्मातः बाहन्ते विश्वामभिमाति नमपवर्त्मान्येषामनूरीयते घृतम् दिये भ्राजन्ते सुमाखासवृष्टिभिः प्रच्यावयन्तो अच्युताचिदोजासा मनोजुगो यन्मारुतो रथेष्वा वृषव्रातासः पृषातीरयुध्वम् प्रयद्रथेषु पृषातीरयुध्वम् वाजे अद्रिम् मरुतो रंहयन्तः उदारुषस्य विष्यन्ति धाराश्चर्मे बोधभिर्व्युन्दन्ति भूमा आवो वहन्तु सप्तायो रघुष्यतो रघुपत्वा नः प्रजीगात बाहुभिः सीदता बर्हिरुरुवः सदस्कृतम् मादयध्वम् मरुतो मध्वो अन्धासः ते वर्धन्तस्वतावसो महित्वनानाकन्तस्थुरुचक्रिरे सदाः विष्णुर्यद्धावद्वृषाणम् मदच्युतम् वयो न सीदन्नधीबर्हिषि प्रिये शूरा इवेद्युयूधयो न जग्माय श्रवस्य वो न पृतानासु येतिरे भयन्ते विश्वा भुवाना मरुद्भ्यो राजान इव त्वेष सन्दृशो नराः त्वष्टा यद्वज्रम् सुकृतम् हिरण्ययम् सहस्राभृष्टिम् स्वपा अवर्तयत् धत्त इन्द्रो नर्यपांसि कर्तवेहन् वृत्रन्निरपामौब्जदर्णवम् ऊर्ध्वन्नो नुद्रे वतन्त ओजासादादृहानञ्चिद्विभिधुर्विपर्वातम् धहन्तो बाणम् मरुतः सुदानावो मते सोमस्यरण्यानि चक्रिरे चिह्नन्नो नुद्रे वतन्तया दिशा सिञ्चन्नुत्सङ्गोतामाय तृष्णदे आगच्छन्तीमवासा चित्रभानवः कामम् विप्रस्य तर्पयन्त धामाभिः यावः शर्मा शशमानाय सन्ति त्रिधातूनि दाशुषे यच्छताधि अस्मभ्यन्तानि मरुतो वियन्तरयिन्नो भक्तवृषणः सुवीरम् मरुतो यस्येति दशर्चस्य सूक्तस्य राहुगणो गौतमो मरुतो गायत्री
मरुतो यस्य हि क्षये पाथा दिवो वीमहसः ससु गोपातामो जनाः यज्ञैर्वा यज्ञवाहसो विप्रस्य वामतीनाम् मरुतः शृणुताहवम् उत वायस्य वाजिनो नु विप्रमदक्षता सगन्ता गोमादिव्रजे अस्य वीरस्य बर्हिषि सुतः सोमो दिविष्टिषु उक्थम् मदश्च शस्यते अस्य श्रोषन्त्वा भुवो विश्वायश्चर्षणीरभि सूरञ्जित्ससृशीरिषाः पूर्वीभिर्हितादाशिमशरद्भिर्मरुतो भयम् अहोभिश्चर्षणीनाम् सुभगः सप्रायज्य वो मरुतो अस्तु मत्याः यस्य प्रयांसि पर्षाथा शशमानस्य वानरस्वेदस्य सत्यशवसः विदाकामस्य वेनातः यूयम् तत्सत्यशवस आविष्कर्तमहित्वना विद्याता विद्युता रक्षाः गूहाता गुह्यन्तमो वियात विश्वामत्रिणम् ज्योतिष्कर्ताय दुष्मसि प्रत्वक्षस इति शरर्चस्य सूक्तस्य राहुगणो गौतमो मरुतो जगति प्रत्वक्षसः प्रतापसो विरप्शिनो नानता अवीथुरारुजीषिणाः जुष्टातमासो नृतामासो अञ्जिभिर्व्यानज्रे केचिदुस्रा इवस्त्रुभिः उपह्वरेषु यदचिद्भय्ययिम् वया इव मरुतः केनाचित्पथा श्चोदन्तिकोषा उपावोरथेष्वाघृतमुक्षता मधुवर्णमर्चाते प्रैषामज्मेषु विथुरे वारे जते भूमिर्यामेषु यद्धा युञ्जते शुभे ते क्रीडयोधुनायो भ्राजा दृष्टयः स्वयम् माहित्वम् पानयन्त धूतायः स हि स्वसृत्पृषादश्वो युवा गणो ओया ईशानस्तवीषीभिरावृतः असि सत्यरुणयावानेद्योऽस्याधियः प्रापिताथा वृषा गणः पितुः प्रत्नस्य जन्मानावदामसि सोमस्य जिह्वा प्रजीगाति चक्षासा यदीमिन्द्रम् शम्यक्वा न आशतादिन्नामानि यज्ञियानि दधिरे श्रियसेकम् भानुभिः सम्मीमिक्षिरे ते रश्मिभिस्तरुक्वाभिः सुखादयाः ते वाशीमन्त इष्मिनो अभीरवो विद्रे प्रियस्य मारुतस्य धाम्नाः आविद्यन्मद्भिरिति षडर्चस्य सूक्तस्य राहुगणो गौतमो मरुतस्त्रिष्टुप् आद्यान्त्ये प्रस्तारपङ्क्तिः पञ्चमी विराट् रूपा आविद्युन्मद्भिर्मरुतस्वर्कैरथेभिर्यातरिष्टिमद्भिरश्वापर्णैः आवर्षिष्ठयान इषावयो न पप्तता सुमायाः तेर्णेभिर्वरमापि शङ्गैः शुभे गञ्यान्तिरथतोर्भिरश्वैः चित्रस्वधीतीवान् भव्यारथस्य जङ्घनन्त भूमा श्रियेकम्बो अधीतनोषु वाशीर्मेधावना न कृणवन्त ऊर्ध्वा युष्मभ्यङ्कम् मारुतः सुजातास्तु विद्युम्नासो धन
जनयन्ते अद्रिम् आनिगृध्राः पर्याव आगुरिमान् धियम् वार्कार्याञ्च देवीम् ब्रह्मा कृण्वन्तो गोतामासो अर्कैरूर्ध्वन्नो नुद्र उत्सधिम् पिबध्यै एतत्यन्नयो जानमचेति सस्वर्हयन्मारुतो गोतामो वः पश्यन् हिरण्यजक्रानयो दंष्ट्रान् विधावातो वराहून् एषास्यावो मरुतोऽनुभर्त्री प्रदिष्टो भति वाघतो न वाणी अस्तो भयद्वृथा सामनस्वधाङ्गभस्त्योः आनो भद्रा इति दशर्चस्य सूक्तस्य राहुगणो गौतमो विश्वे देवास्त्रिष्टुप् आद्याः पञ्चसप्तमी च जगत्यः षष्ठी विराट् स्थाना आनो भद्राः क्रतावो यन्तु विश्वतो दब्धासो अपारीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्जुयतां देवानां रातिरभिनो निवर्तताम् देवानां सख्यमुपासेदिमा भयम् देवान आयुः प्रतीरन्तु जीवसे तान् पूर्वायानि विदाहुमहे वयम् भगम् मित्रमदितिम् दक्षामश्रिधम् हर्यमणम् वरुणम् सोमामश्विना सरस्वतीनः सुभगामयस्करत् तन्नो वातो मयो भुवातु भेषजन्तन्माता पृथिवी तत्पिताद्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतन्धिष्ण्यायुवम् तमीशानम् जगातस्तस्थुषस्पतिम् धियम् जिन्वमवासे हूमहे वयम् पूषा नो यथा वेदासामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रावा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पृषादश्वा मरुतः पृश्नीमातरः शुभय्यावानो विदथेषु जग्मायः अग्निजिह्वामनावः सूरा चक्षसो विश्वे नो देवा अवसागामन्निह भद्रम् कर्णेभिः शृणुयाम देवा भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्व्याशेम देवहीतम् यदायुः शतमिन्नु शरदो अन्ति देवायत्रा नश्चक्राजरसन्तनूना पुत्रासो यत्रा पितरो भवन्ति मानो मद्यारीरिषतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् ऋजुनीतिन इति न वर्चस्य सूक्तस्य राहुगणो गौतमः विश्वे देवा गायत्री अन्त्यानुष्टुप् ऋजुनीति नो वरुणो मित्रो नायतु विद्वान् अर्यमा देवैः सजोषा
वसामानास्ते अप्रामूरामहोभिः व्रता रक्षन्ते विश्वाः ते अस्मभ्यं शर्मायं सन्नमृतामर्त्येभ्यः बाधामाना अपद्विषाः दिनः पथः सुविताय चियन्त्विन्द्रो मरुताः पूषा भगो वन्द्यासः उत नो धियोगो अग्राः पूषन् विष्णवे वायावः कर्तारः स्वस्ति मताः मधुवातारतायते मधुक्षरन्ति सिन्धावः माध्वीर्नः सन्तोषाधीः मधुनक्ता मुतोषसो मधुमत्पार्थिवं रजाः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान् अस्तु सूर्याः माध्वीर्गावो भवन्तु नः शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः त्वं सोमेति त्रयोविंशत्यजस्य सूक्तस्य राहुगणो गौतमः सोमस्त्रिष्टुप् पञ्चम्यादि द्वादशगायत्र्यः सप्तदश्युष्णिक् त्वं सोमप्रचीकितो मनीषा त्वं रजिष्ठमनूनेषि पन्था तव प्रणीति पितरो न इन्दो देवेषु रत्नामभजन्त धीराः त्वं सोमक्रतुभिः सुक्रतुर्भूस्त्वं दक्षैः सुदक्षो विश्ववेदाः त्वं वृषा वृषत्वेभिर्महित्वा द्युम्नेभिर्द्युम्न्या भवो नृचक्षाः राज्ञो नु ते वरुणस्य व्रतानि बृहद्गाभीरन्तवासो मधामा शुचिष्वमासि प्रियो न मित्रो दक्षार्यो अर्यमेवासि सोमा या ते धामानि दिवि या पृथिव्या या पर्वतेष्वोषाधीष्वप्सु तेभिर्नो विश्वैः सुमना अहेळन् राजन् सोमप्रतिहव्यागृभाय त्वं सोमासि सत्पातिस्त्वं राजोतवृत्रः त्वं भद्रो आसि क्रतुः त्वं चासो मनो वशो जीवातुन्नमारामहे प्रियस्तोत्रो वनस्पतिः त्वं सोममहे भगं त्वं यूनाऋतायते दक्षं दधासि जीवसे त्वन्नः सोम विश्वतो रक्षा राजन्नघायतः नरिष्ये त्वा वातः सखा सोमयास्ते वयो भुवा ऊतयः सन्ति ताशुषे ताभिर्नो विता भाव इमै यज्ञमिदं वचो जुजुषाण उपागाहि सोमत्वन्नो वृधे भाव सोमागीर्भिष्ट्वा वयं वर्धयामो वचो विदाः सुमृळीको न आवीश गजस्थानो अमीवः वासुवित्पुष्टिवर्धानः सुमित्रः सोमनो भव सोमारारन्धिनो हृदि गावो नयवासेष्वा
पर्या इव स्व ओक्ये यः सोमसख्येतवारारणद्देवमत्याः तन्दक्षः सजते कविः पुरुष्याणो अभिशस्ते सोमनिपाह्यं हासः सखा सुषेवा एधिनः आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गथे आप्यायस्वमदिन्तमसोमविश्वेभिरंशुभिः भवानः सुश्रवस्तमः सखा वृधे सन्देपयांसि समूयन्तु वाजाः संवृष्ण्यान्यभिमातिशाः आप्यायमानो अमृताय सोमदिविश्रवांस्युत्तमानीधिष्व या ते धामानि हविषाय यजन्ति दाते विश्वा परिभूरस्तु यज्ञम् गयस्थानः प्रतराणः सुवीरो वीरः प्रचारा सोमदुर्यान् सोमो धेनुं सोमो अर्वन्दमाशुं सोमो वीरं कर्मण्यं ददाति सारण्यं विदध्यं सभेयं पितृश्रवाणय्यो ददाश तस्मै अशाल्हयुत्सुप्रदानासु पप्रिं स्वर्षामप्सां वृजनस्य गोपाम् भरेषुरां सुक्षितिं सुश्रवा सञ्जयन्तं त्वामनुमदेम सोमा त्वमिमा ओषाधीः सोमविश्वास्त्वमपो आजनयस्त्वङ्गाः त्वमाता तन्थोर्वा अन्तरिक्षं त्वं ज्योतिषामितमो ववर्थ देवेन नो मनसा देव सोमरायो भागं साहसा वन्नभियुध्य मात्वादानदीशीषे वीर्यस्योभयेभ्यः प्रचिकित्सागविष्टौ एता उत्या इत्यष्टादशर्चस्य सूक्तस्य राहुगणो गौतम उषाः अन्त्यानान्तिसृणामश्विनौ आद्याश्च दस्रो जगत्यः ततोष्टौ त्रिष्टुभः अन्त्याश्चरुष्णिहः एता उत्या उषसः केतुमक्रतपूर्वे अर्धे रजासो भानुमञ्जते निष्कृण्वाना आयुधानीव धृष्णवः प्रतिगावोरुशीर्यन्ति मातराः उदापप्तन्नरुणा भानवो वृथा स्वायुजो अरुशीर्गा आयुक्षता अक्रन्नुषासो वयुनानि पूर्वथारुषन्तं भानुमरुषीरशिश्रयुः अर्चन्ति नारीरपसो न विष्टिभिः समानेन योजानेनापरावताः ईशं वहन्ति सुकृते सुदानवे विश्वेदः यजमानाय सुन्वते अधिपेशां शिवपते नृतुरिवापोर्नुते वक्षा उस्रेव वर्जाहम् ज्योतिर्विश्वस्मै भुवानाय कृण्वती गावो न व्रजं व्यू उषा आवर्तमाः प्रत्यर्चीरुषादस्या अदर्शि वितिष्ठते बाधाते कृष्णमभ्वम् स्वरुन्नपेशो विदथे स्वञ्जन् चित्रं दिवो दुहिता भानुमश्रेत्
अतारिष्मतमासस्पारमस्योषा उच्छन्ती वयुना आकृणोति श्रिये छन्दो न स्मायते विभाति सुप्रतीकासौ मनसाया जीगः भास्वाति नेत्री सूनृतानाम् दिवस्तावे दुहिता गोता मेभिः प्रजावातो नृवतो अश्वा बुद्ध्यानुशोको अग्रा उपामासि वाजान् उषस्तमस्यां यशसं सुवीरं दासप्रावर्गं रयिमश्वा बुद्ध्यम् सुदं साश्रवासाया विभासि वाजप्रसूता सुभगे बृहन्तम् विश्वानि देवी भुवानाभिचक्ष्या प्रतीची चक्षुरुर्विया विभाति विश्वं जीवं चरसे बोधयन्ति विश्वस्य वाचामविदन्मनायोः पुनः पुनर्जायमाना पुराणी सामानं वर्णामभिशुम्भामाना श्वघ्नीवा कृत्नुर्विजामिनानामर्तस्य देवी जरयन्त्यायुः योर्न्वती दिवो अन्ताङ्कबोध्यवस्वसारं सनुतर्यूयोति प्रमिनति मानुष्या युगानि योषा जारस्य चक्षसा विभाति पशून्न चित्रा सुभगा प्रधाना सिन्धुर्नक्षोदा उर्विया व्यश्वैर् अमीनती दैव्यानि व्रतानि सूर्यस्य चेतिरश्मिभिर्दृशाना उषस्तच्चित्रमाभारास्मभ्यम् वाजिनीवती येनातोकम् च तनायम् च धामाहे उषो अद्येह गोमत्यश्वामति विभावरी देवदस्मे व्युच्छसूनृतावती युक्ष्वाहि वाजिनीवत्यश्वाम् अद्यारुणाम् पूषः अथा नो विश्वासौभागान्यावाह अश्विनावर्तिरस्मदा गोमद्दस्राहिरण्यवत् अर्वाग्रथम् समानसानि यच्छतम् या वित्था श्लोकमादिवो ज्योतिर्जनाय चक्रथुः आर ऊर्जम् वहदमश्विना युवम् येह देवामायो भुवा दस्राहिरण्यवर्तनी उषर्बुधो वहन्तु सोमापीतये अग्निशोमामिति द्वादशस्य सूक्तस्य राहुगणो गौतमः अग्निशोमौ त्रिष्टुप् आद्यास्तिस्रोऽनुष्टुभः नवम्यादितिस्रो गायत्र्यः अग्निशोमाविमं सुमे शृणुतं वृषणाहवम् प्रतीसूक्तानि हर्यतं भवादन्दाशु क्षेमयाः अग्निशोमायो अद्य वामिदं वचः सपर्यति तस्मै धत्तं सुवीर्यङ्गवां पोषं स्वश्यम् अग्निशोमाय आहुतिं यो वान्दाशाद्धविष्कृतिम् स प्रजया सुवीर्यं विश्वमायुर्व्यश्नवत् अग्निशोमा चेति तद्वीर्यं वाय्यदमुष्णीतमवसं पणिङ्गाः अवादिरतं वृषा यस्य शेषो विन्दतं ज्योतिरेकं बहुभ्यः युवमेतानि दिविरोचनान्यग्निश्च सोमसक्रातु अधत्तम् युवं सिन्धूङ्ग्रभिषस्ते
आदग्नीशो मावमुञ्चदङ्गृभीतान् आन्यन्दिवो मातरिष्वाजभारामध्यागन्यम् परिष्येनो अद्रेः अग्नीशो मा ब्रह्मणा वा वृधानोर्यज्ञाय चक्रधुर्लोकम् अग्नीशो मा हविषः प्रस्थितस्य वीतम् हर्यातम् वृषणाजुषेथा सुषण्माना स्ववासा हि भूतमथा धत्तं यजामानाय संयोः यो अग्निशो मा हविषा सपर्याद्दे भद्री चामनसा यो घृतेन तस्य व्रतं रक्षतं पातमं हासो विषेजनाय महिषर्मा यच्छतम् अग्नीशो मासवेदसा सहूतीवनतङ्गिराः सन्देवत्रापाभूवथुः अग्नीशो मा वनेन वायो वाङ्घृतेन दाशाति तस्मै दीदयतं बृहत् अग्नीशो मा विमानीनो युवं हव्याजुजोषतम् आयातमुपानः स च अग्नीशो मा बिभृतमर्वातो न आप्यायन्तामुश्रिया हव्यसूदाः अस्मे बलानि मघवत्सु धत्तं कृणुतन्नो अध्वरं सृष्टिमन्तम् शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभायन्नो अस्तु शिवादिशः प्रदिशा उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम् नमो